நீ இன்னைக்கு ஒவ்வொருத்தரும் ஒவ்வொரு ஸ்லோகம் சொல்லுவோம். ரெண்டு ரவுண்ட் வரும். முதல்ல ஹல்வி ஆரம்பிப்போம். நேற்று மாதிரி பிரவிஷ்யது மகாரண்யம் ராமோ ராஜீவலோச்சனः. प्रविश्यतु महारण्यं रामो राजीवलोचनः। प्रविश्यतु महारण्यं रामो राजीवलोचनः। विराधं राक्षसं हत्वा शरभङ्गं ददर्शः। विराधं राक्षसं हत्वा शरभङ्गं ददर्शः। विराधं राक्षसं हत्वा शरभङ्गं ददर्शः। முன்னாடி அவனிஜா இருக்கா? அது ஏ பார்க்கல நானு. அது சொல்றதுதான் இது அன்மியூட் பண்ணு. சரி, அவனிஜா சொல்லு. சுதீக்ஷ்ணம் சாபி அகஸ்த்யம் ச. சுதீக்ஷ்ணம் சாப்யகஸ்த்யம் ச. சுதீக்ஷ்ணம் சாப்யகஸ்த்யம் ச. அகஸ்த்ய भ्रातरं तथा। अगस्त्य भ्रातरं तथा। अगस्त्य भ्रातरं तथा। अगस्त्य वचनाच्चैव। अगस्त्य वचनाच्चैव। अगस्त्य वचनाच्चैव। जग्राहैन्द्रं शरासनं। जग्राहैन्द्रं शरासनं। जग्राहैन्द्रं शरासनं। அடுத்தது கேசவ். खड्गं च प्रीतः। खड्गं च परमप्रीतः। खड्गं च परमप्रीतः। तूणी चाक्षयसायकौ। तूणी चाक्षयसायकौ। तूणी चाक्षयसायकौ। वसतस्तस्य रामस्य। वसतस्तस्य रामस्य। वसतस्तस्य रामस्य। वने वनचरैः सह। वने वनचरैः सह। वने वनचरैः सह। IJKL M யாரும் இல்லை. டி நேற்றுக்கு யாரோ டி திருவிக்ரம பெயர் தான் இன்னைக்கு காணும். நீங்கள் அப்புறம் எஸ் தான். முதல்ல ஸ்ரவன். ஷயோப்யாகமன் சர்வே. ஷயோப்யாகமம் சர்வே. ஷயோப்யாகமம் சர்வே. வதாயாசுரரக்ஷசாம். वधायासुररक्षसां। वधायासुररक्षसां। सतेषां प्रतिशुश्राव। सतेषां प्रतिशुश्राव। सतेषां प्रतिशुश्राव। राक्षसानां तदा वने। राक्षसानां तदा वने। राक्षसानां तदा वने। अर्थ श्रीहरि. प्रतिज्ञातश्च रामेण। प्रतिज्ञातश्च रामेण। प्रतिज्ञातश्च रामेण। वधः संयति रक्षसाम्। वधः संयति रक्षसाम्। वधः संयति रक्षसाम्। ऋषीणामग्निकल्पानाम्। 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 दण्डकारण्यवासिनाम्। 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 नेक्स्ट् श्रीधरन्. तेन तत्रैव वसता। तेन तत्रैव वसता। तेन तत्रैव वसता। जनस्थाननिवासिनी। जनस्थाननिवासिनी। विरूपिता शूर्पणखा। विरूपिता शूर्पणखा। विरूपिता शूर्पणखा। राक्षसी कामरूपिणी। राक्षसी कामरूपिणी। नेक्स्ट् मालोलन्. श्री मालोलन्. ततः शूर्पणखा वाक्यात्। ततः शूर्पणखा वाक्यात्। ततः शूर्पणखा वाक्यात्। उद्युक्तान् सर्वराक्षसान्। उद्युक्तान् सर्वराक्षसान्। उद्युक्तान् सर्वराक्षसान्। खरं त्रिशिरसं चैव। खरं त्रिशिरसं चैव। खरं त्रिशिरसं चैव। दूषणं चैव राक्षसम्। दूषणं चैव राक्षसम्। दूषणं चैव राक्षसम्। निजघानरणे रामः। निजघानरणे रामः। निजघानरणे रामः। तेषां चैव पदानुगान्। तेषां चैव पदानुगान्। तेषां चैव पदानुगान्। वने तस्मिन् निवसत। वने तस्मिन् निवसत। वने तस्मिन् निवसत। जनस्थाननिवासिनां। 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 नेक्स्ट् श्रीविद्या। रक्षसां निहतान्यासु। அடியேன் அவ பெரியவான்னு சொன்னா அடியேன். ஓ அப்படியா, கரெக்ட், ஞாபகம் இல்லை. மஞ்சுளஸ்ரீ. ரக்ஷசாம் நிஹதான்யாசன்னே. रक्षसां निहतान्यासन्। रक्षसां निहतान्यासन्। सहस्राणि चतुर्दश। सहस्राणि चतुर्दश। सहस्राणि चतुर्दश। ततो ज्ञातिवधं श्रुत्वा। ततो ज्ञातिवधं श्रुत्वा। ततो ज्ञातिवधं श्रुत्वा। रावणः क्रोधमूर्छितः। रावणः क्रोधमूर्छितः। रावणः क्रोधमूर्छितः। அடுத்தது அவனிஜா. அடி. சகாயம் वरयामास। சகாயம் वरयामास। சகாயம் वरयामास। मारीचं नाम राक्षसम्। मारीचं नाम राक्षसम्। मारीचं नाम राक्षसम्। वार्यमाणः सुबहुशः। वार्यमाणः सुबहुशः। वार्यमाणः सुबहुशः। मारीचेन स रावणः। मारीचेन स रावणः। मारीचेन स रावणः। हरिणि। न विरोधो बलवता। न विरोधो बलवता। न विरोधो बलवता। क्षमो रावण तेन ते। क्षमो रावण तेन ते। क्षमो रावण तेन ते। अनादृत्य तु तद्वाक्यम्। अनादृत्य तु तद्वाक्यम्। अनादृत्य तु तद्वाक्यम्। रावणः कालचोदितः। रावणः कालचोदितः। रावणः कालचोदितः। जगामसः मारीचः। जगामसः मारीचः। जगामसः मारीचः। तस्याश्रमपदं तदा। तस्याश्रमपदं तदा। तस्याश्रमपदं तदा। तेन मायाविना दूरम्। तेन मायाविना दूरम्। तेन मायाविना दूरम्। अपवाह्य नृपात्मजौ। अपवाक्य नृपात्मजौ। अपवाक्य नृपात्मजौ। श्रवण। जहार भार्यां रामस्य। श्रवण। जहार भार्यां रामस्य। जहार भार्यां रामस्य। गृध्रं हत्वा जटायुषम्। गृध्रं हत्वा जटायुषम्। गृध्रं हत्वा जटायुषम्। गृध्रं च निहतं दृष्ट्वा। गृध्रं च निहतं दृष्ट्वा। गृध्रं च निहतं दृष्ट्वा। श्रुतां श्रुत्वा च मैथिलीं। श्रुतां श्रुत्वा च मैथिलीं। श्रुतां श्रुत्वा च मैथिलीं। अर्थे श्रीहरि। राघव तप्तः। राघवः शोकसन्तपत्। राघवः शोकसन्तप्तो। राघवः ओके। राघवः शोकसन्तप्तः। राघवः शोकसन्तप्तः। विललापाकुलेन्द्रियः। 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 ततस्तेनैव शोकेन। ततस्तेनैव शोकेन। ततस्तेनैव शोकेन। गृध्रं दग्ध्वा जटायुषम्। गृध्रं दग्ध्वा जटायुषम्। गृध्रं दग्ध्वा जटायुषम्। मार्गमानो वने अर्थे श्रीचरन्। मार्गमानो वने सीता। मार्गमानो वने सीता। मार्गमानो वने सीता। முதல் தடவை மார்கன்னு சொன்னாங்க. மகாபிராணம் அல்ப பிராணம் மார்கமானோ மார்கமானோ வனே சீதாம் ராட்சசம் சந்ததர்ஷः। ராட்சசம் சந்ததர்ஷः। ராட்சசம் சந்ததர்ஷः। கபந்தம் நாம ரூபேண। கபந்தம் நாம ரூபேண। கபந்தம் நாம ரூபேண। विकृतं घोरदर्शनम्। विकृतं घोरदर्शनम्। विकृतं घोरदर्शनम्। नेक्स्ट् श्रीमालोडन्। तन्निहत्य महाबाहुः। तन्निहत्य महाबाहुः। तन्निहत्य महाबाहुः। ददाह स्वर्गतश्च सः। तदाह स्वर्गतश्च सः। तदाह स्वर्गतश्च सः। तदाह स्वर्गतश्च सः। तचास्य कथयामास। तचास्य कथयामास। तचास्य कथयामास। तमरीं धर्मचारिणीं। शबरीं धर्मचारिणीं। தூரக்கே கேட்கறது. சரி, நெக்ஸ்ட் ஸ்ரீராம். ஸ்ரமணாம் தர்ம நிபுணாம். ஸ்ரமணாம் தர்ம நிபுணாம். ஸ்ரமணாம் தர்ம நிபுணாம். அபிகச்சேதி ராகவ. அபிகச்சேதி ராகவ. அபிகச்சேதி ராகவ. सोऽभ्यगच्छन् महातेजाः। सोऽभ्यगच्छन् महातेजाः। सोऽभ्यगच्छन् महातेजाः। शबरीं शत्रुसूदनः। शबरीं शत्रुसूदनः। शबरीं शत्रुसूदनः। शबर्या पूजितः सम्यक्। मञ्जुलश्री। शबर्या पूजितः सम्यक्। शबर्या पूजितः सम्यक्। रामो दशरथात्मजः। रामो दशरथात्मजः। रामो दशरथात्मजः। पम्पातीरे हनुमता। पम्पातीरे हनुमता। पम्पातीरे हनुमता। सङ्गतो वानरेणः। सङ्गतो वानरेणः। सङ्गतो वानरेणः। अगैन् अमनिजा। अडियन्। हनुमद्वचनाच्चैव। मद्वचनाच्चैव। हनुमद्वचनाच्चैव। सुग्रीवेण समागतः। सुग्रीवेण समागतः। सुग्रीवेण समागतः। सुग्रीवाय च तत्सर्वम्। सुग्रीवाय च तत्सर्वम्। सुग्रीवाय च तत्सर्वम्। संसद्रामो महाबलः। सद्रामो महाबलः। शंसद्रामो महाबलः। आदितस्तद्यथा वृत्तम्। हरिणी। आदितस्तद्यथा वृत्तम्। आदितस्तद्यथा यथा वृत्तम्। सीतायाश्च विशेषतः। सीतायाश्च विशेषतः। सीतायाश्च विशेषतः। सुग्रीवश्चापि तत्सर्वम्। सुग्रीवश्चापि तत्सर्वम्। सुग्रीवश्चापि तत्सर्वम्। श्रुत्वा रामस्य वानरः। श्रुत्वा रामस्य वानरः, श्रुत्वा रामस्य वानरः. சரி, 60 சொல்லணும். कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः.